मीट द गिम्प इति पाठेस्मिन् सर्वेभ्यः स्वागतम्। राल्फ स्टेनार्ट महाभागः इदं ब्रेमन् इति नॉर्दर्न जर्मनी देशे ध्वन्यंकनं कृतवान् अस्ति। पूर्वस्मिन् पाठे ड्रॉइंग टूल्स इति विषये अहं कांश्चन विषयान् दर्शितवान्। कथञ्चित् अप्लाई जिटर इति इदं कीलकं परित्यक्तम्। अहं तत् कृतवान् इति स्मरामि, किन्तु संपादनवेलायां तत् परित्यक्तं भवेत्। यदा अहम् अत्र रेखाः चित्रयामि तदा इमे मृदुकोणयुक्ताः अपि च लेखन्याः कृताः इव भाति इति भवान् पश्यति। इदानीम् अहम् अप्लै जिटर् इतीदं चित्वा मूल्यम् अर्धं प्रति व्यवस्थापयामि। रङ्गसेचनकूर्चः किञ्चित् विग्रम् भवति, अपि च सीमा पूर्ववत् समं नास्ति इति भवान् पश्यति। वयं मूल्यं वर्धयामः, अपि च इदानीम् अत्र मया रचितरेखाः परितः वितरितबिन्दूनां मेघं भवान् द्रष्टुं शक्नोति। अपि च इदमेव जिटर् इति कीलकस्य रहस्यम्। अत्र अन्यत् समीकरणीयम् अस्ति, पेन् अथवा ब्रश् अपि च इरेसर् इत्यनयोः साधनयोः मध्ये एकः मुख्यभेदः अस्ति इति हेन्सन् महाभागः मह्यं लिखितवान्। इदं क्रियायां द्रष्टुं फोर्ग्राउण्ड् लेयर् इत्यस्य उपरि ट्रान्स्परेन्सि इत्यस्मिन् अर्थात् आल्फा चानल् इतीदं सक्रियं कृत्वा एवमेव किमपि रङ्गसेचनं करोतु। पेन् अथवा ब्रश् इतीदं चितेन बेक्ग्रौण्ड् कलर् इत्यनेन तेन वर्णेन रङ्गसेचनं करोतु, किन्तु इरेसर् इतीदं वर्णं निष्कास्य तत् पारदर्शकं करोति। अस्तु, तत् वयं प्रयतामहे। मम पुरोदेशवर्णः कृष्णः, पृष्ठदेशवर्णः नारङ्गः च अस्ति, अपि च स्तरस्य नाम विस्थूले अस्ति इति भवान् द्रष्टुं शक्नोति। आल्फा चानल् इतीदं चित्रे नास्ति इत्यर्थः। अतः अहम् आल्फा चानल् इतीदं संयुतनं करोमि। अतः इरेसर् इतीदं चिनुमः। अत्र मम पुरोदेशपृष्ठदेशयोः च वर्णः समानः अस्ति, अतः अहं कंट्रोल क्लिक् इतीदं नुत्त्वा नारङ्गं पृष्ठदेशवर्णत्वेन चिनोमि। अतः मूलतः पृष्ठदेशवर्णेन वयं रङ्गसेचनं कुर्वन्तः, अपि च इदानीम् अहं स्तरस्य उपरि दक्षिणनोदनं कृत्वा एड आल्फा चैनल इतीदं चित्वा आल्फा चैनल ऑन इतीदं करोमि। इतः परं नाम कदापि विस्थूले न भवति इति भवान् द्रष्टुं शक्नोति। अपि च इदानीम् इरेसर इतीदं चिनोमि। पुरोदेशः पृष्ठदेशः च वर्णः मार्जितः इति भवान् द्रष्टुं शक्नोति। अहम् इदानीं पेंट ब्रश अपि च रङ्गसेचनं कर्तुं कूर्चानां चयनम् इति विषये अधिकं वक्तुम् इच्छामि। अतः मीट द गिम्प इत्यस्मिन् पाठे वयं ब्रशस् इति विषये चर्चयामः। पेन्सिल् इत्यनेन आरभ्य मम चिन्तनानुसारं डॉड्ज अपि च बर्न् इति साधनपर्यन्तम् अपि ब्रशस् इतीदं बहुभिः साधनैः उपयुज्यमानम् अस्ति। इङ्क् इतीदं परित्यज्य मध्ये विद्यमानसाधनानि इमानि कूर्चम् उपयुञ्जते। अतः अहम् इदानीं पेण्ट् ब्रश् इतीदम् उदाहरणत्वेन चिनोमि। ब्रशस् इति संवादपेटिकायाः नोदनेन अथवा साधनपेटिकायां पेण्ट् ब्रश् इतीदं चित्वा ब्रश् इति विकल्पस्य चयनेन भवान् कूर्चं चेतुं शक्नोति, अपि च कूर्चसमूहं प्राप्तुं शक्नोति। अत्र परितः लघुचिह्नानि सन्ति, यथा कूर्चः अत्र दर्शितः तथा लघु नास्ति इति प्लस् इति चिह्नं सूचयति, अपि च यदा अहं तस्य उपरि नुदामि तदा बृहत् कूर्चं पश्यामि। इदं रक्तत्रिकोणं जीवितकूर्चः अस्ति। इदम् अत्र प्रयतामहे।
इदं किञ्चित् अङ्कनी चित्रणम् इव दृश्यते अपि च अयम् अङ्कनी रेखन्यासः इति कथ्यते। नीलवर्णे विद्यमानाः पैरामेट्रिक ब्रशस् इति कथ्यन्ते। एषा मूलतः गणितीयदशाः सन्ति। इदम् अहं किञ्चित् कालानन्तरं भवते दर्शयामि। केचन अत्र आदर्शकूर्चाः सन्ति। अस्मिन् कूर्चे कृष्णभागः पूर्वदेशवर्णेन पूरितः अस्ति। सन्दर्भे अस्मिन् अयम् कृष्णः अपि च एतेषु आदर्शकूर्चेषु श्वेतभागः न परिवर्तितः, अतः अहम् अत्र रङ्गसेचनं कर्तुं शक्नोमि। अपि च यदि अहम् मम पूर्वदेशवर्णं रक्तं प्रति परिवर्तयामि तर्हि रङ्गसेचने लघुचित्रं रक्तं भवति, अपि च अयम् श्वेतः पृष्ठदेशरूपेण तिष्ठति। मरीचवर्णकूर्चवत् अत्र अन्ये केचन कूर्चाः सन्ति। अत्र अहं नूनं मरीचं स्थापयितुम् अपि च एतेषां मरीचाणां रेखां रचयितुम् अपि शक्नोमि। अयं कूर्चः बहु उपयोगकरः नास्ति, किन्तु भवान् भवदीयकूर्चान् निर्मातुं शक्नोति अपि च ते उपयोक्तुं योग्याः स्युः। अत्र बहु उत्तमः कूर्चः अस्ति। इदं वैन् इति कथ्यते, अपि च वैन् इत्येतस्य एकां रेखां रचयितुं शक्नोति। तत् द्रष्टुं बहु सुन्दरम् अस्ति। भवान् तत् अलङ्कारार्थम् उपयोक्तुं शक्नोति। अग्रिमे अंशफलके विद्यमानं विचित्रकूर्चं वयं पश्यामः। अतः इदानीम् अहं किमपि चित्रयामि, किन्तु ततः पूर्वम् अहं कृष्णं श्वेतञ्च मम वर्णत्वेन उपयुञ्जे। अतः इदानीम् अहं रङ्गसेचनं परितः चतुरस्रस्थानं चित्वा अपि च तत् कण्ट्रोल् सी इत्यनेन अंशफलके प्रतिलेखं करोमि। प्रतिलेखं कर्तुम् अहं क्रमशः एडिट् कापि इत्यत्र गन्तुम् अथवा दक्षिणानोदनं कृत्वा कापि इति कर्तुं शक्नोमि। इदानीम् अहम् अत्र मम पेण्ट् ब्रश् इतीदं चित्वा क्लिप्बोर्ड् इति संवादपेटिकां चिनोमि। भवान् पश्यतु, इदम् अत्र कार्यं न कुर्वन् अस्ति। अहं केवलम् अस्मिन् चयने रङ्गसेचनं कर्तुं शक्नोमि स्म, यतोहि इदं स्थानं चितम् अस्ति अपि च इदं न चितम् अस्ति। अतः शिफ्ट् कण्ट्रोल् ए इति इदं नुत्वा अहम् इदं चिनोमि, अपि च इदानीं रङ्गसेचनं कर्तुं शक्यते। अत्र भवान् पश्यतु, मम लघुपुष्पम् उत्सूच्यते। भवान् एतेषां लघुपुष्पाणां रेखाम् एकाम् अपि चित्रयितुं शक्नोति। इदं तावत् सम्यक् नास्ति, यतोहि पृष्ठदेशः अपि प्रतिलेखितः अस्ति, अपि च प्रत्येकं पुष्पस्य उपरि अन्यपुष्पं प्रतिलेखितम् अस्ति। केवलं चित्रस्य किञ्चित् भागं प्रतिलेखं कृत्वा अपि च अनन्तरं तत् चित्रे यत्र अपेक्षते तत्र चित्रणं करोति चेत् इदं सम्यक् दृश्यते। भवतां लोगोस् इतीदं मुद्रितुम् अथवा चित्रे एकस्य पुरुषस्य वदनम् असंस्कृतेन मुद्रितुम् इदम् उपयोक्तुं शक्यते।
यदा ब्रशस इति पृष्ठम् उद्घाटयामि तत्र तदा अहं किञ्चित् कूर्चाणां विषये परिष्कारं कर्तुं शक्नोमि। स्पेसिंग इतीदम् अत्र प्रथमम् अस्ति। इदानीम् अपि मम अंशफलकस्य कूर्चः चितः अस्ति, अपि च यदा अहं स्पेसिंग इत्यनेन 100% प्रति गच्छामि तदा सुन्दरपुष्पाणां रेखां रचयितुं शक्नोमि। केवलं प्रथमविकल्पस्य नोदनेन अस्यां संवादपेटिकायां भवान् नूतनकूर्चं निर्मातुं शक्नोति, किन्तु अयं सम्पादनविकल्पः अस्ति। अतः द्वितीयविकल्पं चित्वा अत्र अहं नूतनं कूर्चं निर्मातुं शक्नोमि। अहं शेप् इत्यत्र वर्तुलं, चतुष्कोणम् अथवा वज्राकारं चेतुं शक्नोमि। वयं वज्राकारं स्वीकुर्मः। अहं रेडियस् इतीदं परिवर्तयितुं शक्नोमि, अपि च स्पैक्स् इतीदम् अपि कूर्चं प्रति योजयितुं शक्नोमि। अहं मम कूर्चस्य हार्ड्नेस् इतीदं परिवर्त्य मृदु अथवा कठिनम् अपि कर्तुं शक्नोमि इति भवान् द्रष्टुं शक्नोति। अहं आस्पेक्ट् रेशियो इतीदम् अपि परिवर्तयितुं शक्नोमि। कूर्चस्य एङ्गल् इत्यस्य परिवर्तनपूर्वकम् अहम् इदं किञ्चित् अभिनतं कृत्वा स्पेसिङ्ग् इतीदं परिवर्तयितुं शक्नोमि। वयं तत् अत्र कुर्मः। अनेन लघुनक्षत्रेण स्पेसिङ्ग् इतीदं 200 प्रति वर्धयामः। इदानीं नूतनकूर्चस्य निर्माणम् अत्र समापितवान्, अपि च इदम् अहं स्टार् इति कथयामि। भवतः नूतनं स्टार् इतीदं कूर्चम् इदानीं संवादपेटिकायां ब्रशस् इत्यत्र भवान् द्रष्टुं शक्नोति, अपि च यदा भवान् तत् उपयुञ्जते तदा एतत् सदृशनक्षत्रं प्राप्नोति। इदानीं मया इदं केवलकृष्णेन पूरणीयम् अस्ति। गौरवर्णं भवतः पूर्वदेशवर्णत्वेन चिनोतु। अधिकमूल्ययुतं जिटर् इतीदं स्टार् इति कूर्चं प्रति योजयित्वा अत्र नक्षत्रं मुद्रयतु। जिटर् इतीदं किञ्चित् अधिकम् अस्ति इति अहं चिन्तये, अपि च इदं सम्यक् न दृश्यते। नूतनकूर्चं निर्मातुम् अतीवशीघ्रं विधानम् इदम् आसीत्। प्रथमविकल्पस्य चयनेन अहं कूर्चं सम्पादयितुं शक्नोमि। अहं एङ्गल् इतीदं किञ्चित् परिवर्त्य, अपि च अत्र इदं विवर्त्य उपयोक्तुं शक्नोमि। अहं कोणं किञ्चित् परिवर्तितवान्, अतः इदं सम्यक् कार्यं करोति। नूतनकूर्चस्य निर्माणद्वारा गणितीयया व्याख्यातान् भवतः एव कूर्चान् भवान् निर्मातुं शक्नोति। प्रथमविकल्पः नाम नूनं किमपि अंशफलके प्रतिलेखकरणम् इति। पाठे अस्मिन् अन्तिमतया अन्तर्जालतः कूर्चाणां प्राप्तिं दर्शयितुम् इच्छामि। तत् केवलं गिम्प् ब्रशस् इत्यस्य अन्वेषणेन भवति, अपि च भवतः कृते अत्र डिवेण्ट् आर्ट् बै ICTINA इत्यस्य उपरि एकम् उदाहरणम् अस्ति। अत्र लभ्यमानाः कूर्चाः ICTINA इत्यनेन रचिताः सन्ति, अपि च डौन्लोड् इत्यस्य चयनेन अहम् अवारोहणं कर्तुं शक्नोमि। अपि च तान् अहं वृत्तके सेव् इतीदं करोमि। अहं मम वृत्तकं प्रति अवारोहणं कृतवान्, अपि च एकस्मिन् निमेषे एव प्रतिष्ठापनं करोमि।
पत्रम इदं वयं पश्यामः अपि च एते कूर्चाः क्रिएटिव कॉमन्स लाइसेंस इत्यतः प्राप्त आज्ञापत्राः सन्ति तान् आधृत वस्तूनां निर्माणं कर्तुम् अहम् अनुज्ञातः न अस्मि तान् अहम् प्राप्तुम् परिवर्तयितुम् अपि च पुनः जालपुटे स्थापयितुम् अपि न शक्नोमि किन्तु तान् अहम् मूलशृङ्खलम् अपि च ICTना इति नामोल्लेखं कृत्वा उपयोक्तुं तैः सह कार्यं कर्तुम् अपि च मम जालपुटे तान् प्रकाशयितुं शक्नोमि गिम्प ब्रशस् इत्यत्र गन्तुं शृङ्खलम् अस्ति इति अपि च तत्र डिवियेंट आर्ट इत्यत्र तथैव अन्यत्र जालपुटेषु अपि बहु अधिकाः कूर्चाः सन्ति इति भवान् अत्र द्रष्टुं शक्नोति इदं गत 24 घण्टाभ्यः कूर्चेषु अतिविनूतनः प्रसिद्धः च ब्रश् इत्ययम् एकः अस्ति अहम् 1 month इतीदं चिनोमि अपि च इदानीम् अत्र विभिन्नप्रकारकाः बहवः कूर्चाः सन्ति इति भवान् द्रष्टुं शक्नोति अस्तु वयं स्टारडस्ट् एण्ड् पिङ्कल्स् इतीदं स्वीकुर्मः किन्तु इदम् अतीव आश्चर्यं जनयति केनक्स् स्पैक् ब्रश् पैक् इतीदं केनक्स् 57 इत्यनेन इति अस्तु अत्र आज्ञापत्रस्य सूचना नास्ति अतः अहम् इदम् अवारोहणं कृत्वा तस्य उपरि कार्यं कर्तुं शक्नोमि अहं नूनं डौन्लोड् इतीदं नुदामि अत्र गिम्प 2.4 ब्रशस् इत्यस्य सञ्चयः उद्घाटितः अस्ति अपि च star.vbr इतीदं द्रष्टुं शक्नोति अहं vbr इत्यस्य विषये न जानामि किन्तु gbr इति मे तु गिम्प इत्यस्य उत्कृष्टकूर्चाः सन्ति अत्र विद्यमानाः कूर्चाः तु तस्मात् जालपुटात् ICTना इत्यनेन रचिताः सन्ति अहं मम पुरावृत्तसाधनेन इमं सञ्चयम् उद्घाटयामि JPG इत्यत्र विद्यमानं वाटर् कलर्स् इतीदम् अपि च रीड्मी इतिवत् सदृश्यः अन्याः बहुसञ्चिकाः भवान् द्रष्टुं शक्नोति अतः अहं नूनं सर्वं चित्वा अपि च ब्रशस्थितीदं विभागं प्रति कर्षयामि सर्वाणि अत्र सन्ति अपि च अहं केनक्स् स्पैक् ब्रश् पैक् इत्यनेन सह समानं करोमि अहं आर्कैव् मेनेजर् इत्यनेन सञ्चयम् उद्घाटितवान् अत्र गिम्प इत्यस्य कूर्चस्य सञ्चिकाः भवान् पश्यति अतः अहं सर्वं चित्वा मम ब्रशस् इति विभागं प्रति कर्षयामि इदानीं मम कूर्चविभागे सर्वे कूर्चाः प्राप्ताः अतः अहम् आर्कैव् मेनेजर् इतीदं पिधाय अत्र सञ्चयं पिदधामि अपि च गिम्प इतीदं प्रति आगच्छामि किमपि परिवर्तितं नास्ति इति अत्र द्रष्टुं शक्नोति किन्तु रीलोड् ब्रशस् इतीदं चेतुं शक्नोमि इदानीम् अहं बहून् कूर्चान् प्राप्तवान् इति भवान् द्रष्टुं शक्नोति इमे कूर्चाः ICTना इत्यस्मात् आगताः अपि च अहम् अत्र परीक्षितुं शक्नोमि इमे कूर्चाः वाटर् कलर् इतिवत् सन्ति अतः अत्र वाटर् कलर् बाक्स् इत्यस्मात् एकं वर्णं चित्वा चित्रयामि इमे कूर्चाः केवलं मुद्रणार्थम् उपयुज्यन्ते न तु चित्रणार्थम् इमे कूर्चाः जिटर् इतीदं बहु प्राप्ताः सन्ति प्रथमम् अहं पृष्ठदेशं मार्जयामि
अतः अत्रत्याः इमे कूर्चाः कूटकरणं वाटर कलर इतिवत् कर्तुं योग्याः सन्ति अथवा चित्रं परितः आबन्धं रचयितुं उपयोक्तुं शक्नोति। अतः इदानीं केनक्स इति कूर्चान् पश्यामः। अहं तान् पूर्वं न दृष्टवान्, अपि च वयं तत् यतामहे। इमे कूर्चाः बृहदाकारे सन्ति, इदं पुनः मुद्रणार्थं विद्यन्ते, अपि च अतीव भिन्नम् अस्ति। यदा एतैः सह रङ्गसेचनं करोमि तदा न तावत् सम्यक् अस्ति, किन्तु यदा स्पेसिङ्ग् इतीदं वर्धयित्वा अपेसिटि इतीदं न्यूनीकरोमि तदा इदं सम्यक् भवितुम् अर्हति। यदि भवान् किञ्चित् परितः सीमाम् इच्छति तर्हि इदं सम्यक् भवितुम् अर्हति। किन्तु इमे कूर्चाः चित्रणस्य कलाकाराणां कृते रचितम् अस्ति, अपि च भाचित्रकेभ्यः न तावत् उपयोगकरः इति मे चिन्तनम्। किन्तु कदाचित् भवान् तान् उपयोक्तुं मार्गम् अन्विषति। कूर्चविषयके बहु विषयान् चर्चितवान् इति चिन्तयामि। अहम् अनुप्रणीतकूर्चस्य रचनं, चित्रस्य जलनलिका, अपि च वर्णमयकूर्चाणां निर्माणविषये अन्यस्मिन् लघुप्रकाशने विवृणोमि। अधिकविवरणार्थम् http://meetthegimp.org इत्यत्र गच्छतु। अपि च यदि टिप्पणीं प्रेषयितुम् इच्छति तर्हि कृपया info@meetthegimp.org इत्यत्र प्रेषयतु। स्पोकन् ट्युटोरियल् प्रकल्पाय अनुवादकः वासुदेवः, प्रवाचकश्च श्रीनवीनभट्टः, उप्पिनपट्टणम्। धन्यवादाः।